अथ 270तमः सर्गः। तमुक्तवन्तम् वैदेहम् विश्वामित्रो महामुनिः उवाच वचनम् वीरम् वसिष्ठसहितो नृपम्। अचिन्त्यान्यप्रमेयाणि कुलानि नरपुङ्गव। इक्ष्वाकूणाम् विदेहानाम् नैषाम् तुल्योऽस्ति कश्चन। सदृशो धर्मसम्बन्धः सदृशो रूपसम्पदा। रामलक्ष्मणयो राजन् सीता चोर्मिलया सह। वक्तव्यम् च नरश्रेष्ठः श्रूयताम् वचनम् मम। भ्राता यवीयान् धर्मज्ञ एष राजा कुशध्वजः। अस्य धर्मात्मनो राजन् रूपेणाप्रतिमम् भुवि। सुताद्वयम् नरश्रेष्ठपत्न्यर्थम् वरयामहे। भरतस्य कुमारस्य शत्रुघ्नस्य च धीमतः। वरयेते सुते राजंस्तयोरर्थे महात्मनोः। पुत्रा दशरथस्येमे रूपयौवनशालिनः। लोकपालसमाः सर्वे देवतुल्यपराक्रमाः। उभयोरपि राजेन्द्रसम्बन्धेनानुबध्यताम्। इक्ष्वाकुकुलमव्यग्रम् भवतः पुण्यकर्मणः। विश्वामित्रवचः श्रुत्वा वसिष्ठस्य मते तदा जनकः प्राञ्जलिर्वाक्यमुवाच मुनिपुङ्गवौ। कुलम् धन्यमिदम् मन्ये येषाम् तौ मुनिपुङ्गवौ। सदृशम् कुलसम्बन्धम् यदा ज्ञापयतः स्वयम्। एवम् भवतु भद्रम् वः कुशध्वजसुते इमे। पत्न्यौ भजेताम् सहितौ शत्रुघ्नभरताबुभौ। एकाह्ना राजपुत्रीणाम् चतस्ॄणाम् महामुने। पाणीन् गृह्णन्तु चत्वारो राजपुत्रा महाबलाः। उत्तरे दिवसे ब्रह्मन् फल्गुनीभ्याम् मनीषिणः। वैवाहिकम् प्रशंसन्ति भगो यत्र प्रजापतिः। एवमुक्त्वा वचः सौम्यम् प्रत्युत्थाय कृताञ्जलिः। उभौ मुनिवरौ राजा जनको वाक्यमब्रवीत्। परो धर्मः कृतो मह्यम् शिष्योऽस्मि भवतोस्तथा। इमान्यासनमुख्यानि आस्यताम् मुनिपुङ्गवौ। यथा दशरथस्येयम् तथा योध्यापुरी मम। प्रभुत्वेनास्ति सन्देहो यथार्हम् कर्तुमर्हथा। तथा ब्रुवति वैदेहे जनके रघुनन्दनः। राजा दशरथो हृष्टः प्रत्युवाच महीपतिम्। युवामसङ्ख्ये यगुणौ भ्रातरौ मिथिलेश्वरौ। ऋषयो राजसङ्घाश्च भवद्भ्यामभिपूजिताः। स्वस्ति प्राप्नुहि भद्रन्ते गमिष्यामः स्वमालयम्। श्राद्धकर्माणि विधिवद्विधास्य इति चाब्रवीत्। तमापृष्ट्वा नरपतिम् राजा दशरथस्तदा। मुनीन्द्रौ तौ पुरस्कृत्य जगामाशु महायशाः। स गत्वा निलयम् राजा श्राद्धम् कृत्वा विधानतः। प्रभाते काल्यमुत्थाय चक्रे गोदानमुत्तमम्। गवाम् 100,000 च ब्राह्मणेभ्यो नराधिपः। एकैकशो ददौ राजा पुत्रानुद्दिश्य धर्मतः। सुवर्णशृङ्ग्यः सम्पन्नाः सवत्साः कांस्यदोहनाः। गवाम् 100,000 4 पुरुषर्षभः। वित्तमन्यच्च सुबहुद्विजेभ्यो रघुनन्दनः। ददौ गोदानमुद्दिश्य पुत्राणाम् पुत्रवत्सलः। ससुतैः कृतगोदानैर्वृतः सन् नृपतिस्तदा। लोकपालैरिवा भाति वृतः सौम्यः प्रजापतिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 270तमः सर्गः।